वासुदेवाय सान्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुभवनपुरे हन्तभाग्यं जनानाम् नम्राणां सन्निधत्ते सततमपि पुरैसैरनभ्यर्थितानभिः अर्थान् कामानजस्रं वितरसि परमानन्द सान्द्रां गतिं च इदं निशेषलभ्यो परमानन्द पारिजातो हरे त्वं क्षुद्रं तं शुक्रवाणी ध्रुममभिलषति व्यर्थम् अर्थिव्रजोऽयं सूर्यस्पर्धि किरीटमूर्धतिलगत् प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमात्रखसिदोल्लासं सुनासापुडं गण्डोदन्मकरापकुण्डलयुगं कण्डोज्वलत्कौस्तुभं त्वद्ध्रुवं वनमाल्यहारपणल श्रीवत्सदीप्रं भजे केयूराङ्गतकङ्गणोत्तममहारत्नाङ्गुलीयाङ्गिद श्रीमद्बाहुचतुष्कसङ्गतकदा शङ्गारिपङ्गेरुकां काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदामोतिं तवार्तिच्छिदम् पडन्तो नामानि प्रमदपरसिन्धौ निपतिताः स्मरन्तो रूपं ते परत कथयन्तो गुणगदाः चरन्तो ये भक्ता त्वयि खलु रमन्ते परममुन् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमभिजते पूजनविधौ भवन्मूर्त्यालोके नयनमदते पादतुलसी परिक्राणे क्राणं श्रवणमभिदे चारुचरिते श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द दशकम् 60 गोपी वस्त्रापहरणम् मदनाधुरचेतसोन्वखं भवदङ्कृद्वयदास्य काम्यया यमुना तडसीं निसैकतीं तरलाक्षो गिरिजां समार्चिचन् तव नाम कदारदासमं सुदृशप्रादरुपागदा नदीम् उपकारशतैरपूजयन् दयितो नन्दसुधो भवेदिति इति मासमुपाहितव्रताः तरलाक्षीरभिवीक्ष्यता भवान् करुणामृदुलोदधीतडं समयासि तदनुग्रहे च या नियमावसितौ निजाम्बरं तडसीमन्यवमुच्यतास्तदा यमुना जलकेलनाकुलाः पुरस्तत्त्वामवलोक्य लज्जिताः त्रपया नमिताननास्वथो वनिता स्वम्बरजालमन्दिके निहितं परिगृह्य भूरुहो बिडपं त्वं तरसादिरूढवान् इक तावदुपेत्य नीयतां वसनं वसुदृशो यथा यथम् इति नर्म मृदुस्मिते त्वयि ब्रुवदी व्यामुमुखे वधूजनैः अयि जीवचिरं किशोर नस्तवतासीरवशी शीकरोषि किं प्रदिशम्बरमम्बुजे क्षणेति उदितस्त्वं स्मितमेव दत्तवान् अधिरुह्य तडं कृताञ्जलिः परिशुद्धा स्वगतिर्निरीक्षताः वसनान्यखिलान्यनुग्रहं पुनरेवं गिरमप्यदा मुदा विदितं ननु वो मनीषितं वदितारस्त्विह योग्यमुत्तरं यमुना पुलिने सचन्द्रिकाः क्षणदा इत्यबलास्त्वमूचिवान् उपकर्ण्य भवन्मुखच्युतं मधुनिष्यन्ति वजो मृगीदृशक प्रणयादयि वीक्षते वदनाब्जं शनकैर्गृहं गताः इति नन्वनुगृह्य वल्लभिः विपिनां देषु पुरेव सञ्चरन् करुणाशिशिरो हरे हर त्वरया मे सकलामयावलिं श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते। थैंक यू।